श्री स्तोत्ररत्नम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि स्वादयन्निह सर्वेषाम् त्रय्यन्तार्थम् सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रः तम् वन्दे यामुनाह्वयम् यत्पदाम्भोरुहध्यान विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहम् यामुनेयम् नमामि तम् नमो नमो यामुनाय यामुनाय नमो नमः नमो नमो यामुनाय यामुनाय नमो नमः नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्वज्ञानानुरागमहिमातिशयान्तसीम्ने नाथाय नाथमुनयेऽत्र परत्र चापि नित्यम् यदीयचरणौ शरणम् मदीयम् भूयो नमो परिमिताच्युतभक्तितत्त्वज्ञानामृताब्धिपरिवाह शुभैर्वचोभिः लोकेऽवतीर्ण परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनाम्बराय तत्त्वेन यश्चिदचिदीश्वर तत्स्वभाव भोगापवर्ग तदुपाय गतिरुदारः सन्दर्शयन्निरमिमीतपुराणरत्नम् तस्मै नमो मुनिवराय पराशराय मातापिता युवतयस्तनया विभूतिः सर्वम् यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलम् प्रणमामि मूर्ध्ना यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति यस्मिन् अस्मन्मनोरथपथः सकलः समेति स्तोष्यामि नः कुलधनम् कुलदैवतम् तत् पादारविन्दमरविन्दविलोचनस्य तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि शर्वपितामहाद्यैः कर्तुम् तदीयमहिमस्तुतिमुद्यताय मह्यम् नमोऽस्तु कवये निरपत्रपाय यद्वाश्रमावधि यथामतिवाप्यशक्तः स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः कोमज्जतोरणुकुलाचलयोर्विशेषः किञ्चैष शक्यतिशयेन न तेऽनुकम्प्यः स्तोतापि तु स्तुतिकृतेन परिश्रमेण तत्र श्रमस्तु सुलभो मम मन्दबुद्धेः इत्युद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमूनि नालम् प्रभो भवितुमेव कुतः प्रवृत्तिः एवम् निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन्न चित्रमिदमाश्रितवत्सलत्वम् स्वाभाविकानवधिकातिशयेषितृत्वम् नारायणत्वयि न मृष्यति वैदिकः कः ब्रह्मा शिवः शतमखः परमस्वराडिति एतेऽपि यस्य महिमार्णवविप्रुषस्ते
कः श्रीश्रियः परमसत्त्वसमाश्रयः कः कः पुण्डरीकनयनः पुरुषोत्तमः कः कस्यायुतायुतशतैककलांशकांशे विश्वम् विचित्रचिदचित्प्रविभागवृत्तम् वेदापहारगुरुपातकदैत्यपीडाद्यापद्विमोचनमहिष्ठफलप्रदानैः कोऽन्यः प्रजा पशुपती परिपाति कस्य पादोदकेन स शिवः स्वशिरोधृतेन कस्योदरे हरविरिञ्च मुखः प्रपञ्चः को रक्षति मम जनिष्ठ च कस्य नाभेः क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः कः केन वैष परवानिति शक्यशङ्कः त्वाम् शीलरूपचरितैः परमप्रकृष्टः सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदाम् मतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोद्धुम् उल्लङ्घितत्रिविधसीमसमातिशायिः सम्भावनम् तव परिभ्रडिमस्वभावम् मायाबलेन भवतापि निगूह्यमानम् पश्यन्ति केचिदनिशम् त्वदनन्यभावाः यदण्डमण्डान्तरगोचरम् च यत् दशोत्तराण्यावरणानि यानि च गुणाः प्रधानम् पुरुषः परम् पदम् परात्परम् ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुः शुचिः मृदुर्दयालुर्मधुरस्थिरः समः कृते कृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतो दधिः उपर्युपर्यब्ज भुवोऽपि पूरुषान् प्रकल्प्यते ये शतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते त्वदाश्रितानाम् जगदुद्भवस्थितिप्रणाशसंसारविमोचनादयः भवन्ति लीलाविधयश्च वैदिकाः त्वदीयगम्भीरमनोनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमान् त्वच्चरणारविन्दे अकिञ्चनोऽनन्यगतिश्चरण्य त्वत्पादमूलम् शरणम् प्रपद्ये न निन्दितम् कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहम् विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कूलमिवासि लब्धः त्वयापि लब्धम् भगवन्निदानीम् अनुत्तमम् पात्रमिदम् दयायाः अभूतपूर्वम् मम भावि किम् वा सर्वम् सहे मे सहजम् हि दुःखम् किम् तु त्वदग्रे शरणागतानाम् पराभवो नाथ न तेऽनुरूपः निरास कस्यापि न तावदुत्सहे महेश हातुम् तव पादपङ्कजम् रुषा निरस्तोऽपि शिशुस्तनन्धयः न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनिपादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकम् हि वीक्षते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित्
यथा तथा वापि सकृत्कृतोऽञ्जलिः तथैव मुष्णात्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवाशु शुक्षणिम् क्षणेन निर्वाप्य पराञ्च निर्वृतिम् प्रयच्छति त्वच्चरणारुणाम्बुजद्वयानुरागामृतसिन्धुशीकरः विलासविक्रान्तपरावरालयम् नमस्य दार्तिक्षपणे कृतक्षणम् धनम् मदीयम् तव पादपङ्कजम् कदा नु साक्षात्करवाणि चक्षुषा कदा पुनः शङ्करथाङ्गकल्पकध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमत्वच्चरणाम्बुजद्वयम् मदीयमूर्धानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससम् स्मितातसीसूनसमामलच्छविम् निमग्ननाभिम् तनुमध्यमुन्नतम् विशालवक्षस्थलशोभिलक्षणम् चकासतम् ज्याकिणकर्कशैः शुभैः चतुर्भिराजानुविलम्बिभिर्भुजैः प्रियावतंसोत्पलकर्णभूषणश्लथालकाबन्धविमर्दशंसिभिः उदग्रपीनाम् सविलम्बिकुण्डलालकावलीबन्धुरकम्बुकन्धरम् मुखश्रियान्यकृतपूर्णनिर्मलामृतांशु बिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबुद्धमुग्धाम्बुजचारुलोचनम् सविभ्रमभ्रूलतमुज्ज्वलाधरम् शुचिस्मितम् कोमलगण्डमुन्नसम् ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गशङ्खासि गदाधनुर्वरैः लसत्तुलस्य वनमालयोज्ज्वलम् चकर्थयस्या भवनम् भुजान्तरम् तव प्रियम् धाम यदीयजन्मभूः जगत्समस्तम् यदपाङ्गसंश्रयम् यदर्थमम्भोधिरमन्ध्यबन्धि च स्ववैश्वरूप्येण सदानुभूतयापि अपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनी फणामणिप्रातमयूखमण्डलप्रकाशमानोदरदिव्यधामनी निवासशय्यासनपादुकांशुकोपधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषताम् गतैः यथोचितम् शेष इतीरिते जनैः दासः सखा वाहनमासनम् ध्वजः यस्ते वितानम् व्यजनम् त्रयीमयः उपस्थितम् तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दकिणाङ्कशोभिना त्वदीयभुक्तोज्झितशेषभोजिना त्वया नृसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदितत् तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः त्वदानुकूल्यैकरसैस्तवोचितैः गृहीत तत्तत्परिचारसाधनैः निषेव्यमाणम् सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भरप्रबुद्धया मुग्धविदग्धलीलया क्षणाणुवत्क्षिप्तपरादिकालया प्रहर्षयन्तम् महिषीम् महाभुजम् अचिन्त्य दिव्याद्भुतनित्ययौवनस्वभावलावण्यमयामृतो दधिम्
श्रियश्रियम् भक्तजनैकजीवितम् समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन्निरन्तरम् प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथजीवितः दिगशुचिमविनीतम् निर्दयम् मामलज्जम् परमपुरुषयोऽहम् योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैर्ध्यातुमत्यन्तदूरम् तव परिजनभावम् कामये कामवृत्तः अपराधसहस्रभाजनम् पतितम् भीमभवार्णवोदरे अगतिम् शरणागतम् हरे कृपया केवलमात्मसात्कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणि भगवन् भवदुर्दिने पथः स्खलितम् मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततः दयनीयस्तव नाथ दुर्लभः तदहम् त्वदृतेन नाथवान् मदृते त्वम् दयनीयवान्न च विधिनिर्मितमेतमन्वयम् भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणतोऽसानि यथा तथाविधः तदयम् तव पादपद्मयोः अहमद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहम् सकलम् तद्धि तवैव माधव नियतस्वमिति प्रबुद्धधीः अथवा किम् नु समर्पयामि ते अवबोधितवानि माम् यथा मयि नित्याम् भवदीयताम् स्वयम् कृपयैव मनन्यभोग्यताम् भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनाम् भवनेष्वस्त्वपि कीटजन्म मे इतरावसथेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना सकृत्वदाकारविलोकनाशया तृणे कृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यताम् नय क्षणेऽपि ते यद्विरहोति दुःसहः न देहम् न प्राणान्न च सुखमशेषाभिलषितम् न चात्मानम् नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतम् नाथ क्षणमपि सहे यातु शतधा विनाशम् तत्सत्यम् मधुमथन विज्ञापनमिदम् दुरन्तस्यानादेरपरिहरणीयस्य महतः निहीनाचारोऽहम् नृपशुरशुभस्यास्पदमपि दयासिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारम् स्मारम् गुणगणमितीच्छामि गतभिः अनिच्छन्नप्येवम् यदि पुनरितीच्छन्निवरजः तमश्छन्नश्छद्मस्तुतिवचनभङ्गीमरचयम् तथापीत्थम् रूपम् वचनमवलम्ब्यापि कृपया त्वमेवैवम् भूतम् धरणिधर मे शिक्षय मनः पिता त्वम् माता त्वम् दयिततनयस्त्वम् प्रियसुहृत् त्वमेव त्वम् मित्रम् गुरुरसि गतिश्चासि जगताम् त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहम् प्रपन्नश्चैवम् सत्यहमपि तवैवास्मि हि भरः जनित्वाहम् वंशे महति जगति ख्यातयशसाम् शुचीनाम् युक्तानाम् गुणपुरुषतत्त्वस्थितिविदाम्
निसर्गादेव त्वच्चरणः कमलैकान्तमनसाम् अधोधः पापात्मा शरणदनिमज्जामि तमसि अमर्यादक्षुद्रश्चलमतिरसूया प्रसवभूः कृतघ्नो दुर्मानी स्मरपरवशो वञ्चनपरः नृशंसः पापिष्ठः कथमहमितो दुःखजलधेः अपारादुत्तीर्णस्तव परिचरेयम् चरणयोः रघुवर यदभूस्त्वम् तादृशो वायसस्य प्रणत इति दयालुर्यच्च चैत्यस्य कृष्ण प्रतिभवमपराद्धुर्मुग्धसायुज्य दोभूः वद किमपदमागस्तस्य तेऽस्ति क्षमायाः ननु प्रपन्नः सकृदेव नाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरतः प्रतिज्ञाम् मदेकवर्जम् किमिदम् व्रतम् ते अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्री स्तोत्ररत्नम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि स्वादयन्निह सर्वेषाम् त्रय्यन्तार्थम् सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रः तम् वन्दे यामुनाह्वयम् यत्पदाम्भोरुहध्यान विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहम् यामुनेयम् नमामि तम् नमो नमो यामुनाय यामुनाय नमो नमः नमो नमो यामुनाय यामुनाय नमो नमः नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्वज्ञानानुरागमहिमातिशयान्तसीम्ने नाथाय नाथमुनयेऽत्र परत्र चापि नित्यम् यदीयचरणौ शरणम् मदीयम् भूयो नमो परिमिताच्युतभक्तितत्त्वज्ञानामृताब्धिपरिवाह शुभैर्वचोभिः लोकेऽवतीर्ण परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनाम्बराय तत्त्वेन यश्चिदचिदीश्वर तत्स्वभाव भोगापवर्गतदुपाय गतिरुदारः सन्दर्शयन्निरमिमीतपुराणरत्नम् तस्मै नमो मुनिवराय पराशराय मातापिता युवतयस्तनया विभूतिः सर्वम् यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलम् प्रणमामि मूर्ध्ना
यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति यस्मिन् अस्मन्मनोरथपथः सकलः समेति स्तोष्यामि नः कुलधनम् कुलदैवतम् तत् पादारविन्दमरविन्दविलोचनस्य तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि शर्वपितामहाद्यैः कर्तुम् तदीयमहिमस्तुतिमुद्यताय मह्यम् नमोऽस्तु कवये निरपत्रपाय यद्वाश्रमावधि यथामतिवाप्य शक्तः स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः कोमज्जतोरणुकुलाचलयोर्विशेषः किञ्चैष शक्यतिशयेन न तेऽनुकम्प्यः स्तोतापि तु स्तुतिकृतेन परिश्रमेण तत्र श्रमस्तु सुलभो मम मन्दबुद्धेः इत्युद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमूनि नालम् प्रभो भवितुमेव कुतः प्रवृत्तिः एवम् निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन्न चित्रमिदमाश्रितवत्सलत्वम् स्वाभाविकानवधिकातिशयेषितृत्वम् नारायणत्वयि न मृष्यति वैदिकः कः ब्रह्मा शिवः शतमखः परमस्वराडिति एतेऽपि यस्य महिमार्णवविप्रुषस्ते कः श्रीश्रियः परमसत्त्वसमाश्रयः कः कः पुण्डरीकनयनः पुरुषोत्तमः कः कस्यायुतायुतशतैककलांशकांशे विश्वम् विचित्रचिदचित्प्रविभागवृत्तम् वेदापहारगुरुपातकदैत्यपीडाद्यापद्विमोचनमहिष्ठफलप्रदानैः कोऽन्यः प्रजापशुपती परिपाति कस्य पादोदकेन स शिवः स्वशिरोधृतेन कस्योदरे हरविरिञ्च मुखः प्रपञ्चः को रक्षति मम जनिष्ठ च कस्य नाभेः क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः कः केन वैष परवानिति शक्यशङ्कः त्वाम् शीलरूपचरितैः परमप्रकृष्टः सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदाम् मतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोद्धुम् उल्लङ्घितत्रिविधसीमसमातिशायिः सम्भावनम् तव परिभ्रडिमस्वभावम् मायाबलेन भवतापि निगूह्यमानम् पश्यन्ति केचिदनिशम् त्वदनन्यभावाः यदण्डमण्डान्तरगोचरम् च यत् दशोत्तराण्यावरणानि यानि च गुणाः प्रधानम् पुरुषः परम् पदम् परात्परम् ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुः शुचिः मृदुर्दयालुर्मधुरस्थिरः समः कृते कृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतो दधिः उपर्युपर्यब्जभुवोऽपि पूरुषान् प्रकल्प्यते ये शतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते त्वदाश्रितानाम् जगदुद्भवस्थितिप्रणाशसंसारविमोचनादयः भवन्ति लीलाविधयश्च वैदिकाः त्वदीयगम्भीरमनोऽनुसारिणः
नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमान् त्वच्चरणारविन्दे अकिञ्चनोऽनन्यगतिश्चरण्य त्वत्पादमूलम् शरणम् प्रपद्ये न निन्दितम् कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहम् विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कूलमिवासि लब्धः त्वयापि लब्धम् भगवन्निदानीम् अनुत्तमम् पात्रमिदम् दयायाः अभूतपूर्वम् मम भावि किम् वा सर्वम् सहे मे सहजम् हि दुःखम् किम् तु त्वदग्रे शरणागतानाम् पराभवो नाथ न तेऽनुरूपः निरास कस्यापि न तावदुत्सहे महेश हातुम् तव पादपङ्कजम् वृषा निरस्तोऽपि शिशुस्तनन्धयः न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनिपादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकम् हि वीक्षते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मुष्णात्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवाशु शुक्षणिम् क्षणेन निर्वाप्य पराञ्च निर्वृतिम् प्रयच्छति त्वच्चरणारुणाम्बुजद्वयानुरागामृतसिन्धुशीकरः विलासविक्रान्तपरावरालयम् नमस्य दार्तिक्षपणे कृतक्षणम् धनम् मदीयम् तव पादपङ्कजम् कदा नु साक्षात्करवाणि चक्षुषा कदा पुनः शङ्करथाङ्गकल्पकध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमत्वच्चरणाम्बुजद्वयम् मदीयमूर्धानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससम् स्मितातसीसूनसमामलच्छविम् निमग्ननाभिम् तनुमध्यमुन्नतम् विशालवक्षस्थलशोभिलक्षणम् चकासतम् ज्याकिणकर्कशैः शुभैः चतुर्भिराजानुविलम्बिभिर्भुजैः प्रियावतंसोत्पलकर्णभूषणश्लथालकाबन्धविमर्दशंसिभिः उदग्रपीनाम् सविलम्बिकुण्डलालकावलीबन्धुरकम्बुकन्धरम् मुखश्रियान्यकृतपूर्णनिर्मलामृतांशु बिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबुद्धमुग्धाम्बुजचारुलोचनम् सविभ्रमभ्रूलतमुज्ज्वलाधरम् शुचिस्मितम् कोमलगण्डमुन्नसम् ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गशङ्खासि गदाधनुर्वरैः लसत्तुलस्य वनमालयोज्ज्वलम् चकर्थयस्या भवनम् भुजान्तरम् तव प्रियम् धाम यदीयजन्मभूः जगत्समस्तम् यदपाङ्गसंश्रयम् यदर्थमम्भोधिरमन्ध्यबन्धि च स्ववैश्वरूप्येण सदानुभूतयापि
अपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनी फणामणिप्रातमयूखमण्डलप्रकाशमानोदरदिव्यधामनी निवासशय्यासनपादुकांशुकोपधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषताम् गतैः यथोचितम् शेष इतीरिते जनैः दासः सखा वाहनमासनम् ध्वजः यस्ते वितानम् व्यजनम् त्रयीमयः उपस्थितम् तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दकिणाङ्कशोभिना त्वदीयभुक्तोज्झितशेषभोजिना त्वया नृसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदितत् तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः त्वदानुकूल्यैकरसैस्तवोचितैः गृहीत तत्तत्परिचारसाधनैः निषेव्यमाणम् सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भरप्रबुद्धया मुग्धविदग्धलीलया क्षणाणुवत्क्षिप्तपरादिकालया प्रहर्षयन्तम् महिषीम् महाभुजम् अचिन्त्य दिव्याद्भुतनित्ययौवनस्वभावलावण्यमयामृतो श्रियश्रियम् भक्तजनैकजीवितम् समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन्निरन्तरम् प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथजीवितः धिगशुचिमविनीतम् निर्दयम् मामलज्जम् परमपुरुषयोऽहम् योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैर्ध्यातुमत्यन्तदूरम् तव परिजनभावम् कामये कामवृत्तः अपराधसहस्रभाजनम् पतितम् भीमभवार्णवोदरे अगतिम् शरणागतम् हरे कृपया केवलमात्मसात्कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणी भगवन् भवदुर्दिने पथः स्खलितम् मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततः दयनीयस्तव नाथ दुर्लभः तदहम् त्वदृतेन नाथवान् मदृते त्वम् दयनीयवान्न च विधिनिर्मितमेतमन्वयम् भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणतोऽसानि यथा तथाविधः तदयम् तव पादपद्मयोः अहमद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहम् सकलम् तद्धि तवैव माधव नियतस्वमिति प्रबुद्धधीः अथवा किम् नु समर्पयामि ते अवबोधितवानि माम् यथा मयि नित्याम् भवदीयताम् स्वयम् कृपयैव मनन्यभोग्यताम् भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनाम् भवनेष्वस्त्वपि कीटजन्म मे इतरावसथेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना
सकृत्वदाकारविलोकनाशया तृणे कृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यताम् नय क्षणेऽपि ते यद्विरहोति दुःसहः न देहम् न प्राणान्न च सुखमशेषाभिलषितम् न चात्मानम् नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतम् नाथ क्षणमपि सहे यातु शतधा विनाशम् तत्सत्यम् मधुमथन विज्ञापनमिदम् दुरन्तस्यानादेरपरिहरणीयस्य महतः निहीनाचारोऽहम् नृपशुरशुभस्यास्पदमपि दया सिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारम् स्मारम् गुणगणमितीच्छामि गतभिः अनिच्छन्नप्येवम् यदि पुनरितीच्छन्निव रजः तमश्छन्नश्छद्मस्तुतिवचनभङ्गीमरचयम् तथापीत्थम् रूपम् वचनमवलम्ब्यापि कृपया त्वमेवैवम् भूतम् धरणिधर मे शिक्षय मनः पिता त्वम् माता त्वम् दयिततनयस्त्वम् प्रियसुहृत् त्वमेव त्वम् मित्रम् गुरुरसि गतिश्चासि जगताम् त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहम् प्रपन्नश्चैवम् सत्यहमपि तवैवास्मि हि भरः जनित्वाहम् वंशे महति जगति ख्यातयशसाम् शुचीनाम् युक्तानाम् गुणपुरुषतत्त्वस्थितिविदाम् निसर्गादेव त्वच्चरणः कमलैकान्तमनसाम् अधोधः पापात्मा शरणदनिमज्जामि तमसि अमर्यादक्षुद्रश्चलमतिरसूया प्रसवभूः कृतघ्नो दुर्मानी स्मरपरवशो वञ्चनपरः नृशंसः पापिष्ठः कथमहमितो दुःखजलधेः अपारादुत्तीर्णस्तव परिचरेयम् चरणयोः रघुवर यदभूस्त्वम् तादृशो वायसस्य प्रणत इति दयालुर्यच्च चैत्यस्य कृष्ण प्रतिभवमपराद्धुर्मुग्धसायुज्य दोभूः वद किमपदमागस्तस्य तेऽस्ति क्षमायाः ननु प्रपन्नः सकृदेव नाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरतः प्रतिज्ञाम् मदेकवर्जम् किमिदम् व्रतम् ते अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीद मद्वृत्तमचिन्तयित्वा अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीद मद्वृत्तमचिन्तयित्वा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्री स्तोत्ररत्नम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि स्वादयन्निह सर्वेषाम् त्रय्यन्तार्थम् सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रः तम् वन्दे यामुनाह्वयम् यत्पदाम्भोरुहध्यान विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहम् यामुनेयम् नमामि तम्। नमो नमो यामुनाय
यामुनाय नमो नमः। नमो नमो यामुनाय, यामुनाय नमो नमः। नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये, नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये, नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्वज्ञानानुरागमहिमातिशयान्तसीम्ने, नाथाय नाथमुनयेऽत्र परत्र चापि, नित्यम् यदीयचरणौ शरणम् मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्वज्ञानामृताब्धिपरिवाह शुभैर्वचोभिः, लोकेऽवतीर्ण परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनाम्बराय। तत्त्वेन यश्चिदचिदीश्वर तत्स्वभाव भोगापवर्गतदुपाय गतिरुदारः, सन्दर्शयन्निरमिमीतपुराणरत्नम्, तस्मै नमो मुनिवराय पराशराय। मातापिता युवतयस्तनया विभूतिः, सर्वम् यदेव नियमेन मदन्वयानाम्। आद्यस्य नः कुलपतेर्वकुलाभिरामम्, श्रीमत्तदङ्घ्रियुगळम् प्रणमामि मूर्ध्ना। यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति यस्मिन्, अस्मन्मनोरथपथः सकलः समेति। स्तोष्यामि नः कुलधनम् कुलदैवतम् तत्, पादारविन्दमरविन्दविलोचनस्य। तत्त्वेन यस्य महिमार्णवशीकराणुः, शक्यो न मातुमपि सर्वपितामहाद्यैः। कर्तुम् तदीयमहिमस्तुतिमुद्यताय, मह्यम् नमोऽस्तु कवये निरपत्रपाय। यद्वाश्रमावधि यथामतिवाप्य शक्तः, स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः। वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः, कोमज्जतोरणुकुलाचलयोर्विशेषः। किञ्चैष शक्यतिशयेन न तेऽनुकम्प्यः, स्तोतापि तु स्तुतिकृतेन परिश्रमेण। तत्र श्रमस्तु सुलभो मम मन्दबुद्धेः, इत्युद्यमोऽयमुचितो मम चाब्जनेत्र। नावेक्षसे यदि ततो भुवनान्यमूनि, नालम् प्रभो भवितुमेव कुतः प्रवृत्तिः। एवम् निसर्गसुहृदि त्वयि सर्वजन्तोः, स्वामिन्न चित्रमिदमाश्रितवत्सलत्वम्। स्वाभाविकानवधिकातिशयेषितृत्वम्, नारायणत्वयि न मृष्यति वैदिकः कः। ब्रह्मा शिवः शतमखः परमस्वराडिति, एतेऽपि यस्य महिमार्णवविप्रुषस्ते। कः श्रीश्रियः परमसत्त्वसमाश्रयः कः, कः पुण्डरीकनयनः पुरुषोत्तमः कः। कस्यायुतायुतशतैककलांशकांशे, विश्वम् विचित्रचिदचित्प्रविभागवृत्तम्। वेदापहारगुरुपातकदैत्यपीडाद्यापद्विमोचनमहिष्ठफलप्रदानैः, कोऽन्यः प्रजापशुपती परिपाति कस्य, पादोदकेन स शिवः स्वशिरोधृतेन। कस्योदरे हरविरिञ्च मुखः प्रपञ्चः, को रक्षति मम जनिष्ठ च कस्य नाभेः।
क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः कः केन वैष परवानिति शक्यशङ्कः त्वाम् शीलरूपचरितैः परमप्रकृष्टः सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदाम् मतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोद्धुम् उल्लङ्घितत्रिविधसीमसमातिशायिः सम्भावनम् तव परिभ्रडिमस्वभावम् मायाबलेन भवतापि निगूह्यमानम् पश्यन्ति केचिदनिशम् त्वदनन्यभावाः यदण्डमण्डान्तरगोचरम् च यत् दशोत्तराण्यावरणानि यानि च गुणाः प्रधानम् पुरुषः परम् पदम् परात्परम् ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुः शुचिः मृदुर्दयालुर्मधुरस्थिरः समः कृते कृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतो दधिः उपर्युपर्यब्ज भुवोऽपि पूरुषान् प्रकल्प्यते ये शतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते त्वदाश्रितानाम् जगदुद्भवस्थितिप्रणाशसंसारविमोचनादयः भवन्ति लीलाविधयश्च वैदिकाः त्वदीयगम्भीरमनोऽनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमान् त्वच्चरणारविन्दे अकिञ्चनोऽनन्यगतिश्चरण्य त्वत्पादमूलम् शरणम् प्रपद्ये न निन्दितम् कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहम् विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कूलमिवासि लब्धः त्वयापि लब्धम् भगवन्निदानीम् अनुत्तमम् पात्रमिदम् दयायाः अभूतपूर्वम् मम भावि किम् वा सर्वम् सहे मे सहजम् हि दुःखम् किम् तु त्वदग्रे शरणागतानाम् पराभवो नाथ न तेऽनुरूपः निरास कस्यापि न तावदुत्सहे महेश हातुम् तव पादपङ्कजम् रुषा निरस्तोऽपि शिशुस्तनन्धयः न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनिपादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकम् हि वीक्षते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मुष्णात्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवाशु शुक्षणिम् क्षणेन निर्वाप्य पराञ्च निर्वृतिम् प्रयच्छति त्वच्चरणारुणाम्बुजद्वयानुरागामृतसिन्धुशीकरः विलासविक्रान्तपरावरालयम् नमस्य दार्तिक्षपणे कृतक्षणम् धनम् मदीयम् तव पादपङ्कजम् कदा नु साक्षात्करवाणि चक्षुषा
कदा पुनः शङ्करथाङ्गकल्पकध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमत्वच्चरणाम्बुजद्वयम् मदीयमूर्धानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससम् स्मितातसीसूनसमामलच्छविम् निमग्ननाभिम् तनुमध्यमुन्नतम् विशालवक्षस्थलशोभिलक्षणम् चकासतम् ज्याकिणकर्कशैः शुभैः चतुर्भिराजानुविलम्बिभिर्भुजैः प्रियावतंसोत्पलकर्णभूषणश्लथालकाबन्धविमर्दशंसिभिः उदग्रपीनाम् सविलम्बिकुण्डलालकावलीबन्धुरकम्बुकन्धरम् मुखश्रियान्यकृतपूर्णनिर्मलामृतांशुबिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबुद्धमुग्धाम्बुजचारुलोचनम् सविभ्रमभ्रूलतमुज्ज्वलाधरम् शुचिस्मितम् कोमलगण्डमुन्नसम् ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गशङ्खासि गदाधनुर्वरैः लसत्तुलस्य वनमालयोज्ज्वलम् चकर्थयस्या भवनम् भुजान्तरम् तव प्रियम् धाम यदीयजन्मभूः जगत्समस्तम् यदपाङ्गसंश्रयम् यदर्थमम्भोधिरमन्ध्यबन्धि च स्ववैश्वरूप्येण सदानुभूतयापि अपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनी फणामणिप्रातमयूखमण्डलप्रकाशमानोदरदिव्यधामनी निवासशय्यासनपादुकांशुकोपधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषताम् गतैः यथोचितम् शेष इतीरिते जनैः दासः सखा वाहनमासनम् ध्वजः यस्ते वितानम् व्यजनम् त्रयीमयः उपस्थितम् तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दकिणाङ्कशोभिना त्वदीयभुक्तोज्झितशेषभोजिना त्वया नृसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदितत् तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः त्वदानुकूल्यैकरसैस्तवोचितैः गृहीत तत्तत्परिचारसाधनैः निषेव्यमाणम् सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भरप्रबुद्धया मुग्धविदग्धलीलया क्षणाणुवत्क्षिप्तपरादिकालया प्रहर्षयन्तम् महिषीम् महाभुजम् अचिन्त्य दिव्याद्भुतनित्ययौवनस्वभावलावण्यमयामृतोदधिम् श्रियश्रियम् भक्तजनैकजीवितम् समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन्निरन्तरम् प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथजीवितः धिगशुचिमविनीतम् निर्दयम् मामलज्जम् परमपुरुषयोऽहम् योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैर्ध्यातुमत्यन्तदूरम् तव परिजनभावम् कामये कामवृत्तः
अपराधसहस्रभाजनम् पतितम् भीमभवार्णवोदरे अगतिम् शरणागतम् हरे कृपया केवलमात्मसात् कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणी भगवन् भवदुर्दिने पथः स्खलितम् मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततः दयनीयस्तव नाथ दुर्लभः तदहम् त्वदृतेन नाथवान् मदृते त्वम् दयनीयवान्न च विधिनिर्मितमेतमन्वयम् भगवन् पालय मास्म जीहपः वपुरादिषु योऽपि कोऽपि वा गुणतोऽसानि यथा तथाविधः तदयम् तव पादपद्मयोः अहमद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहम् सकलम् तद्धि तवैव माधव नियतस्वमिति प्रबुद्धधीः अथवा किम् नु समर्पयामि ते अवबोधितवानि माम् यथा मयि नित्याम् भवदीयताम् स्वयम् कृपयैव मनन्यभोग्यताम् भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनाम् भवनेष्वस्त्वपि कीटजन्म मे इतरावसथेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना सकृत्वदाकारविलोकनाशया तृणे कृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यताम् नय क्षणेऽपि ते यद्विरहोति दुःसहः न देहम् न प्राणान्न च सुखमशेषाभिलषितम् न चात्मानम् नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतम् नाथ क्षणमपि सहे यातु शतधा विनाशम् तत्सत्यम् मधुमथन विज्ञापनमिदम् दुरन्तस्यानादेरपरिहरणीयस्य महतः निहीनाचारोऽहम् नृपशुरशुभस्यास्पदमपि दया सिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारम् स्मारम् गुणगणमितीच्छामि गतभिः अनिच्छन्नप्येवम् यदि पुनरितीच्छन्निव रजः तमश्छन्नश्छद्मस्तुतिवचनभङ्गीमरचयम् तथापीत्थम् रूपम् वचनमवलम्ब्यापि कृपया त्वमेवैवम् भूतम् धरणिधर मे शिक्षय मनः पिता त्वम् माता त्वम् दयिततनयस्त्वम् प्रियसुहृत् त्वमेव त्वम् मित्रम् गुरुरसि गतिश्चासि जगताम् त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहम् प्रपन्नश्चैवम् सत्यहमपि तवैवास्मि हि भरः जनित्वाहम् वंशे महति जगति ख्यातयशसाम् शुचीनाम् युक्तानाम् गुणपुरुषतत्त्वस्थितिविदाम् निसर्गादेव त्वच्चरणः कमलैकान्तमनसाम् अधोधः पापात्मा शरणदनिमज्जामि तमसि अमर्यादक्षुद्रश्चलमतिरसूया प्रसवभूः कृतघ्नो दुर्मानी स्मरपरवशो वञ्चनपरः नृशंसः पापिष्ठः कथमहमितो दुःखजलधेः अपारादुत्तीर्णस्तव परिचरेयम् चरणयोः रघुवर यदभूस्त्वम् तादृशो वायसस्य प्रणत इति दयालुर्यच्च चैत्यस्य कृष्ण प्रतिभवमपराद्धुर्मुग्धसायुज्य दोभूः
वद किमपदमागस्तस्य तेऽस्ति क्षमायाः ननु प्रपन्नः सकृदेव नाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरतः प्रतिज्ञाम् मदेकवर्जम् किमिदम् व्रतम् ते अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहम् नाथ मुनिम् विलोक्य प्रसीदमद्वृत्तमचिन्तयित्वा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।